दशकं 5 व्यक्तमिदं न किञ्चित् भवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतो त्वय्या गतायां लयं नो मृत्युश्च तदामृतं च समभूत् नाग्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषी त्वयि तदा निर्लीनताम् आययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगतौ ईक्षांसि सृक्ष्यात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्या सहायक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वन्महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधताम् आसाद्य वैकारिको भूयस्तैजसतामसौ इति भवन् आद्येन सत्त्वात्मना देवानीन्द्रियमालिनो कृत दिशा वातार्कभाष्यश्विनो वह्नीन्द्राच्युतमित्रकान् विदुविदे श्रीरुद्रशारीरकान् भूमल्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनाद् आध्यात्म्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणाः देवाश्च जाता पृथङ् नो शेकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविध सूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यता निघटयन् हैरण्यमण्डं व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयं साहस्रैकरपादमूर्धनिवहैः निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिप समां त्रायस्व सर्वामयात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।